अंदर की नमस्कार ना पेरु श्रीनिधि नेनु बेंगलूरलो उंटुन्नानु नेनु ऐदव तरगति चदुवुतुन्नानु नेनु कैटगरी टू लो पार्टिसिपेट चेस्तुन्नानु ई रोजु नेनु नाइन्थ चैप्टर लो ओकटि निंची पदि वरकु श्लोकालु चेप्पबोतुन्नानु ज्ञानानंदमयं देवं निर्मलं स्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञान सहितं यज्ञात्वा मोक्षशेषुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययं अश्रद्धदानाः पुरुषाः धर्मस्यास्य परन्तपा अप्राप्य मां निवर्तन्ते मृत्यु संसारवत्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतबृन्न च भूतस्थः ममात्मा भूत भावनः यताकाशस्थितो नित्यं वायु सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारया सर्वभूतानि कौन्तेया प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्थानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्या विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जया उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेया जगद्विपरिवर्तते थैंक यू।